नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो तमेव प्रत्यक्षं ब्रह्मासि तमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। श्रीगुरुभ्यो नमः। तत्र ब्रह्मानन्दवल्यां तृतीयः अनुवाकः आरब्धः अस्ति। प्राणं देवा अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते। सर्वमेव त आयर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते इति। तस्यैष एव शारीर आत्मा यः पूर्वस्य। तत्र पूर्वम् अन्नमयकोशस्य विवरणमुक्त्वा तादृशे अन्नमयकोशे आत्मत्वचिन्तनं कृत्वा पुनः तादृशस्य अनात्मभूतस्य अन्नमयकोशस्य आत्मत्वं निषिध्य तस्य अन्तः कश्चन प्राणमयकोशः वर्तते तत्र आत्मचिन्तनं कर्तव्यम् इति प्रारम्भः कृतः। समर्थनवाक्यम् एवं वर्तते प्राणं देवानुप्राणन्ति इत्यादि। तत्सर्वम् अस्माभिः दृष्टम्। अनन्तरं इदानीं स हि परमार्थतः आत्मा सर्वेषाम् इत्येतदपि अर्थादुक्तं भवति। तत्र पूर्वम् एवं मनोमयादिभिः पूर्वपूर्वव्यापिभिः उत्तरोत्तरैः सूक्ष्मैः आनन्दमयान्तैः आकाशादिभूतारब्धैः अविद्याकृतैः आत्मवन्तः सर्वे प्राणिनः। कथं मनोमयः आत्मा इति तत्र इदानीम् उच्यमानमस्ति। यतः पूर्वं प्राणमयस्य उक्त्वा तस्माद्वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः इत्यारब्धम्। तथा च इदानीं प्राणमयस्यापि अन्तः यः विद्यते मनोमयः तत्र इदानीम् आत्मचिन्तनं कर्तव्यम् इत्यर्थः। तथा च एवं मनोमयादिभिः पूर्वपूर्वव्यापिभिः उत्तरोत्तरैः सूक्ष्मैः आनन्दमयान्तैः अर्थात् पूर्वं पूर्वं स्थूलं भवति उत्तरोत्तरं सूक्ष्मं भवति। तथा च पूर्वपूर्वतन स्थूलकोशानाम् आत्मत्वेन विद्यमानाः ये सूक्ष्मकोशाः वर्तन्ते अग्रे तैः आनन्दमयान्तैः अर्थात् आनन्दमयकोशपर्यन्तम् आकाशादिभूतारब्धैः आकाशादिभूतैः आरब्धैः इत्युक्ते एते सर्वेपि बुद्धिः मनः अनन्तरम् इन्द्रियाणि स्थूलशरीरम् एतावत्पर्यन्तमपि तत्र आकाशादिभूतैः एतानि सर्वाणि उत्पन्नानि अतः भौतिकानि इत्युच्यन्ते।
तथा च अविद्याकृतैः आत्मवन्तः सर्वे प्राणिनः। एतेषां सर्वेषामपि जनिमत्वे हेतुः अविद्या एव। अतः अविद्यानिमित्ततया उत्पन्नत्वादेव एते अविद्याकृताः इत्युच्यन्ते। तथा च अविद्याकृतैः आत्मवन्तः सर्वे प्राणिनः, अर्थात् एते सर्वेपि सर्वेषामपि प्राणिनां भवन्ति इत्यर्थः। पञ्चकोशाः अपि कथं वर्तन्ते इत्युक्ते आत्मत्वेन वर्तन्ते, अर्थात् शुद्धे आत्मनि तादात्म्यसम्बन्धेन वर्तन्ते। तथा च भिन्नाः सन्तः अपि अभिन्नात्मत्वम् अभिन्नरूपं प्राप्नुवन्ति, अभेदं प्राप्नुवन्ति इव। तथा च तादात्म्यसम्बन्धो नाम भेदसहिष्णुरभेदः इत्युच्यते। तथा इदानीं ते सर्वे सन्ति। तथा च आत्मत्वेनैव गृह्यन्ते व्यवहारकाले एते सर्वेपि। अहं गच्छामि, अहं मूकः, काणः, बधिरः, अहं चिन्तयामि, अहं निश्चिनोमि। अत्र सर्वत्रापि तत्र अनात्मभूतानां धर्माः तादात्म्येन आत्मनि आरोप्यन्ते। अतः तादात्म्याध्यासः इत्युच्यते। अतः एतैः सर्वैः आत्मवन्तः सर्वे प्राणिनः, सर्वे प्राणिनः एतैः सर्वैरपि कोशैः विशिष्टाः एव सन्ति। तथा स्वाभाविकेनापि आकाशादिकारणेन नित्येन अविकृतेन सर्वगतेन सत्यज्ञानानन्तलक्षणेन पञ्चकोशातिकेन सर्वात्मना आत्मवन्तः। अर्थात् कोशाः ये वर्तन्ते तेषां तु एवं स्वरूपमस्ति। किमिति? तत्र सूक्ष्मत्वं वर्तते, अनन्तरम् आकाशादि भूतैः उत्पन्नत्वं वर्तते, एवमेव अविद्याकृतत्वं वर्तते। किन्तु स्वाभाविकेनापि आकाशादि कारणेन, स्वाभाविकेन इत्युक्ते अकल्पितत्वम् उच्यते। अकल्पितं नाम पारमार्थिकमित्य नाम वस्तुतः इत्यर्थः। पारमार्थिकमिति न, वस्तुतः इत्यर्थः। नाम कल्पितत्वं नास्ति इत्यर्थः। एतेषां सर्वेषामपि आत्मत्वं किं रूपं? कल्पितत्वं। नाम तत्र कल्पना क्रियते, उपासनं क्रियते। अन्नमयः आत्मा, कुतः? अन्नमयात्, नाम अन्नेनैव एतत् सर्वं जायते इति कृत्वा अन्नमयः आत्मा इति कल्पितं तत्। इदानीं तु वस्तुतः शुद्धः आत्मा यः वर्तते पञ्चकोशेभ्यः व्यतिरिक्तः, यं प्रदर्शयितुमेव पञ्चकोशानां परिचयः इदानीम् आरब्धो वर्तते, तादृश शुद्धः यः आत्मा वर्तते स तु स्वाभाविकः। स्वाभाविकः नाम अकल्पितः। अनन्तरम् तत्र स्वाभाविकेन अपि आकाशादिकारणेन, अर्थात् वस्तुतः आकाशादिकारणत्वं ब्रह्मण्येव वर्तते, शुद्धे आत्मनि एव वर्तते। तादृशेन नित्येन इत्युच्यते। अर्थात् तत्र आकाशादिकारणत्वं यदुच्यते शुद्धस्य आत्मनि, इदानीं शुद्धस्य आत्मनः विषये उच्यमानमस्ति। पूर्वं तु पञ्चकोशानां विषये उक्तं। पञ्चकोशाः जन्याः। केन जन्याः इत्युक्ते पञ्चभूतैः जन्याः। किन्तु वस्तुतः यः आत्मा वर्तते अग्रे प्रदर्श्यमाणः, सः तु आकाशादीनामपि कारणं वर्तते इति एकं। कथं कारणत्वं तस्य इति चेत् अधिष्ठानरूपत्वेन। अधिष्ठानं नाम तत्र भ्रमोपादान अज्ञानविषयत्वम् अधिष्ठानत्वं। भ्रमोपादान अज्ञानविषयत्वं। तथा च अत्र इदानीम् अज्ञानविषयत्वं वर्तते। भ्रमकारणीभूत अज्ञानं यत् तद्विषयत्वं चैतन्ये वर्तते। तादृशचैतन्यम् इत्यर्थः। शुद्धचैतन्यं सर्वाधारः अस्ति। तादृशचैतन्ये एव सर्वमिदं कल्पितमस्ति अथवा आरोपितं वर्तते। तर्हि आरोपार्थं किमपेक्षते? अध्यासः इति आरोपस्य अन्यन्नाम पारिभाषिकं नाम भवति। तत्र अध्यासस्य लक्षणकथनावसरे किमुक्तं? परत्र पूर्वदृष्टावभासः इत्युच्यते। स्मृतिरूपः परत्र पूर्वदृष्टावभासः। अवभासः इत्यत्र तत्र पुनः अवमतो वा अवसन्नो वा भासः अवभासः इति भामतीकारैः प्रदर्शितम्। अनन्तरं तदेव संक्षिप्तं लक्षणं भवति। विस्तृतं लक्षणं तावत् स्मृतिरूपः, तस्य विवरणं तत् स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति। अवभासः इति तु समानम्। अवभास्यते, कुत्र अवभास्यते इति चेत् परत्र इत्युक्तं। परत्र इति दलेन किमुच्यते? सत्ये अधिष्ठाने इत्युच्यते। अत एव वस्तुनि अवस्तुनः आरोपः अध्यारोपः। वस्तुनि नाम कोऽर्थः? सत्यत्वं तत्र स्यात्। आरोप्य विषयः यः, अर्थात् यत्र आरोप्यते तस्य तु सत्यत्वम् अपेक्षितम्। आरोपणीयं यद्वर्तते तत्तु मिथ्या
तथा च यदारोप्यते तन्मिथ्या यत्र आरोप्यते तस्य सत्यत्वम् अतः अधिष्ठानस्य सत्यत्वम् अपेक्षितं तादृश सत्य अधिष्ठानं वयं स्वीकुर्मः इति कृत्वैव शून्यवादिभिः अस्माकं च नाम शून्यवादिभिः सह अस्माकं भेदः सिद्ध्यति शून्यवादिनं तु किं वदन्ति शून्यवादिनः किं वदन्ति इति चेत् सर्वं शून्यं तथा च अधिष्ठानस्यापि नाम अधिष्ठानं न स्वीकुर्वन्ति ते निरधिष्ठानकभ्रमं ते स्वीकुर्वन्ति अस्माकं मते तु परत्र अर्थात् सत्ये अधिष्ठाने वस्तुनि तथा च एकं सत्यं भवति आरोपस्थले अपरं तु मिथ्या भवति सत्ये अनृतस्य आरोपः तदेव सत्यानृतमिथुनीकरणम् इत्यादिभिरपि उक्तं तदेव अत्र उच्यते अयमात्मा किं रूपः इति चेत् सर्वाधिष्ठानरूपः तदेव तस्य कारणत्वमपि अर्थात् सर्वेषामपि कल्प्यमानानां सर्वेषामपि तत्र कश्चन आश्रयः अपेक्षितः खलु स एव आश्रयः एषः इत्यर्थः आश्रयो नाम अत्र अधिष्ठानरूपः यतः वस्तुतः आश्रयत्वं तस्य न सम्भवति कुतः आरोपितं खलु तत् आरोपितं चेत् तन्नास्त्येव तद् बाध्यते तर्हि बाध्यमानस्य तस्य वस्तुतः आश्रयत्वं न सम्भवति किन्तु आश्रयत्वेन अभिमतं भवति चैतन्यम् अतः स्वाभाविकेनापि अकल्पितरूपेण आकाशादिकारणेन नाम आकाशादीनाम् अधिष्ठानत्वेन रूपेण ज्ञायमानस्य इत्यर्थः तेन नित्येन अविकृतेन तथा च अधिष्ठानरूपेण सर्वकल्पना अधिष्ठान भूतेन अनन्तरं पुनः तत् किं रूपम् इति चेत् यथा अन्नमयादयः परिच्छिन्नाः न तथा परिच्छिन्नः शुद्धः आत्मा तस्य भेदः उच्यते कथं नित्येन अविकृतेन सर्वगतेन सत्यज्ञान अनन्तलक्षणेन तत्र नित्येन इत्युक्ते तत्र तस्य विनाशित्व परिच्छिन्नत्व परिणामित्वानि वारयति अर्थात् तत्र विनाशित्वं तस्मिन् नास्ति इत्यर्थः नित्येन इत्युक्ते किं निवार्यते तस्य आत्मनः विनाशित्वं निवार्यते अविकृतेन इत्युक्ते तत्र परिच्छिन्नत्वं निवार्यते विकारित्वं नास्ति आत्मनि इत्युक्ते अर्थः आत्मा विकारो न भवति कस्यचन कार्यं न भवति यदि कार्यं भवति तदानीं कालिकपरिच्छिन्नत्वं तस्य आयाति यतः तज्जायते इति कृत्वा यज्जायते तस्य प्रागभावोऽपि भवति अनन्तरं नश्यति इति कृत्वा तस्य ध्वंसप्रतियोगित्वमपि आयाति इत्यतः कालिकपरिच्छिन्नत्वम् आयाति तादृशपरिच्छिन्नत्वमपि तस्मिन् नास्ति अनन्तरम् अविकृतेन सर्वगतेन नाम अपरिणामित्वं तस्य उच्यते एवं रूपेण सत्यज्ञान अनन्तलक्षणेन इत्युक्ते यत् पूर्वमुक्तं तत्र सत्यं ज्ञानमनन्तं ब्रह्म इति पूर्वोक्त सत्यज्ञानादि रूपेण पञ्चकोशातिकेन एवं रूपेण पञ्चकोशातिकेन इत्युक्ते पञ्चकोश व्यतिरिक्तस्वभावकेन सर्वात्मना आत्मवन्तः अर्थात् सर्वात्मना नाम तत्र सर्व आनन्त्यरहितेन इत्यर्थः सर्वविध आनन्त्यं न सर्वविध अन्तरहितेन इत्यर्थः तथा च सर्वविध आनन्त्यं तस्मिन् अस्ति इत्येव अर्थः अनन्तरं तेन इत्युक्ते अपरिच्छिन्नेन नित्येन शुद्धेन ज्ञानरूपेण आत्मना वस्तुतः सर्वेपि आत्मवन्तः मुख्यस्वरूपवन्तः इत्यर्थः अतः ते सर्वेपि प्राणिनः वस्तुतः एतादृशशुद्धेन नित्येन आत्मना तत्र आत्मवन्तो नाम तादृश आत्मा एव एतेषां सर्वेषां स्वरूपमित्यर्थः आत्मशब्दस्य स्वरूपमित्यर्थः अतः तदेव तस्य स्वरूपं वर्तते पञ्चकोशादयस्तु कल्पितेन रूपेण इदानीम् उपासनार्थम् उच्यन्ते तादृशशुद्धात्मा एव वस्तुतः सर्वेषां स्वरूपं तदवगमनाय एव इदानीम् अयं प्रयासः आरब्धो वर्तते इति स्मारयन्ति तथा च स हि परमार्थतः आत्मा सर्वेषाम् इत्येतदपि अर्थानुक्तं भवति स एव वस्तुतः सर्वेषां परमार्थतः आत्मा नाम अत्र स्वरूपमस्ति इत्यर्थः तर्हि इदानीं प्रत्येकमपि कोशे इदमेव वस्तुतः जीवस्य स्वरूपम् इति वदत्या श्रुत्या
अग्रे वस्तुतः यत् स्वरूपभूतः आत्मा यः वर्तते तद् ज्ञापयितुं सा श्रुतिः सर्वत्र कोशे पृथक् कोशेऽपि आत्मत्वं कल्पयति उपासनार्थम्। अनन्तरं स हि परमार्थता आत्मा सर्वेषामिति एतदपि अर्थादुक्तं भवति। अग्रे प्राणं देवा अनुप्राणन्ति इत्युक्तं तत् कस्मादित्याह। अर्थात् प्राणमनु सर्वे देवाः अनुप्राणन्ति इति पूर्वमुक्तं। प्राणं देवाः अनुप्राणन्ति इति तत् कुतः इति इदानीम् उच्यते। तत् कस्मादित्याह। तत् कस्मात् इत्युक्ते प्राणस्य सर्वप्राणिचेष्टा हेतुत्वम् उक्तम्। तत् किमर्थं नाम कस्मात् इति आकाङ्क्षायाम् इदमुच्यते। प्राणो हि यस्माद् भूतानां प्राणिनाम् आयुः जीवनं तस्मात् प्राणमनु जीवन्ति प्राणम् अनु प्राणन्ति। अर्थात् प्राणो हि यस्माद् भूतानाम् आयुः जीवनं तस्मात् इत्यर्थः। नाम प्राणस्य सर्वेषां भूतानां जीवनहेतुत्वं वर्तते। यस्मिन् सति सर्वे जीवन्ति यस्मिन् असति न जीवन्ति अतः तादृश प्राणस्य सर्वभूत जीवनहेतुत्वं वर्तते इत्यर्थः। कुत्र उक्तम् इति चेत् प्रमाणमस्ति। किं प्रमाणं? श्रुतिरेव प्रमाणं। का श्रुतिः? यावद्यस्मिन् शरीरे प्राणो वसति तावदायुः इति श्रुत्यन्तरा। यावत् हि अस्मिन् शरीरे प्राणो वसति यावत्कालपर्यन्तं प्राणः अस्मिन् शरीरे वसति अथवा भवति तावत्पर्यन्तं तस्य आयुः अपि जीवनमपि भवति इति श्रुत्यन्तरात्। का श्रुतिरिति चेत् कौशीतकी उपनिषदि इदं श्रुतमस्ति। तस्मात् सर्वायुषम् अत एव तस्मात् सर्वायुषमुच्यते। तस्मात् सर्वायुषमुच्यत इति वाक्यमस्ति। अतः सर्वायुषम् इत्युच्यते। तस्मात् सर्वायुषमुच्यते इति वाक्येन प्राणस्य सर्वायुष्त्वम् उक्तम्। सर्वेषामपि आयुष्त्वमुक्तं। तथा च तल्लोकेऽपि प्रसिद्धमस्ति। श्रुत्या एव तद् ज्ञातव्यमिति नास्ति। कुतः? सर्वेषाम् आयुः सर्वायुः सर्वायुरेव सर्वायुषम् इत्युच्यते। सर्वेषाम् आयुः सर्वायुः सर्वायुरेव सर्वायुषम्। तथा च तस्मात् सर्वायुषमुच्यते। सर्वेषाम् आयुरिति उच्यते इत्यर्थः। कथं लोकेऽपि प्रसिद्धिः अस्य इति चेत् प्राणापगमे मरणप्रसिद्धेः। यदि प्राणाः गच्छन्ति तदानीं तस्य मरणं जातं सः नष्टः इत्यादिकम् उच्यते। तथा च तस्य वर्तमानत्वे प्राणस्य कारणत्वं वर्तते। तस्मिन् सति नाम प्राणेषु सत्सु जीवः वर्तते। तेषाम् अभावे जीवः न भवति। अतः जीवनमिति यत् कार्यं वर्तते तज्जीवनं प्राणे सत्येव सम्भवति। अतः सर्वायुषम् इत्युच्यते। प्रसिद्धं हि लोके सर्वायुष्टं प्राणस्य। लोके ईदृश सर्वायुष्टं लोके प्रसिद्धमस्ति। यतः प्राणाः सन्ति चेदेव जीवनं भवति इति सर्वे जानन्ति। अतः अस्मात् बाह्यात् असाधारणात् अन्नमयात् आत्मनः अपक्रम्य अन्तःसाधारणं प्राणमयम् आत्मानं ब्रह्म उपासते ये अहमस्मि प्राणः सर्वभूतानाम् आत्मा आयुः जीवनहेतुत्वात् इति ते सर्वमेव आयुः अस्मिन् लोके यन्ति न अपमृत्युना म्रियन्ते प्राक् प्राप्ताद् आयुषः इत्यर्थः। अत्र नैके विषयाः उक्ताः। इदानीम् उपासनं जायमानमस्ति। तस्य इदानीं फलश्रवणं क्रियते। अत्र इदानीं प्राणमयकोशे किमिति ये एवं रूपेण अहं तत्र प्राणः अस्मि। कीदृशः प्राणः अस्मि? सर्वेषामपि भूतानाम् आत्मरूपः प्राणः अस्मि। केन रूपेण? जीवनहेतुत्वेन रूपेण। तथा च इदानीं कथम् उपासनं क्रियते? अहं सर्वेषामपि जीवनहेतुभूतः प्राणः अस्मि इति उपासनं कर्तव्यमित्यर्थः। इदानीम् एतादृशस्य उपासनस्य किं फलं तदुच्यते। तस्य विवरणम् अतः नाम इदानीम् एवं रूपेण अस्मादिति यत् तत्र उच्यते
अस्मादित्यस्य चाक्षुषप्रत्यक्षसिद्धात् इत्यर्थः। तथा च अतः अस्मात् इति अग्रे अस्ति। अतः अस्मात् बाह्यात्, अस्मात् नाम को अर्थः? एवं रूपेण अन्नमयस्य विषये इदानीम् उच्यमानमस्ति। अन्नमयस्य तत्र उपासनं कृत्वा ततः परं प्राणमयस्य क्रियते। तर्हि अन्नमये आत्मबुद्धिः कृता पूर्वं, तादृश अन्नमयस्य विषये उक्त्वा अनन्तरं प्राणमयस्य उच्यते। इदं तु अन्नमयस्य विशेषणं किमिति? अतः अस्मात्, अस्मात् नाम एवं रूपेण प्रत्यक्षादि प्रमाणैः ज्ञायमानात् अन्नमयात् बाह्यात्, अत्यन्तं बाह्यं वर्तते इदम्। अतः इदं नाम अन्नमयकोशः अत्यन्तं बाह्यः वर्तते, बहिरस्ति। अतः बाह्यात् असाधारणात्, असाधारणात् इति एकं विशेषणम् अन्नमयस्य। कुतः? अन्नमयकोशः सर्वेषामपि एकैकस्यापि पृथग्भूतः अस्ति। एकैकस्य जीवस्यापि अन्नमयकोशः भिन्नः। तथा च बाह्यात् असाधारणात् अन्नमयात्, अन्नमयात् आत्मनः, पूर्वम् आत्मत्वेन परिकल्पितात् अपक्रम्य इत्युच्यते। अपक्रम्य नाम अपक्रमणम् आत्मत्वबुद्धिपरित्यागः। तर्हि पूर्वं प्रथमे पर्याये अन्नमये आत्मत्वबुद्धिः कृता, तादृश आत्मत्वबुद्धिं परित्यज्य इत्यर्थः। कुत्र आत्मत्वबुद्धिं परित्यज्य? अन्नमयकोशे। कीदृशः अन्नमयकोशः सः? अत्यन्तं बहिर्विद्यमानः। तदेव उच्यते अस्मात् असाधारण। अपि च किं रूपः? प्रत्येकं जीवस्य प्रत्येकमेव भवति अन्नमयकोशः, तथा च नाम स्थूलशरीरम्। अतः अस्माद् असाधारणात् अन्नमयाद् आत्मनः अपक्रम्य इत्युक्ते आत्मत्वबुद्धिं निस्सार्य अन्तः साधारणम्, अन्तः विद्यमानं साधारणञ्च सर्वेषां समानभूतः वायुः, तथा च प्राणः साधारणं प्राणम् अयमात्मानं ब्रह्म उपासते। तर्हि एतादृशं प्राणम् अयमात्मानं ब्रह्म उपासते, प्राणरूपम् आत्मानं ये ब्रह्म उपासते, बहुवचने उपास्ते, उपासाते, उपासते। तथा च ये तावत् तादृश प्राणात्मनि ये उपासनां बुद्धिं स्थापयन्ति, उपासनां च कुर्वन्ति, तस्य तादृशानां कीदृश उपासनम्? अहमस्मि प्राणः सर्वभूतानाम् आत्मा आयुः जीवनहेतुत्वादिति। ये एवं रूपेण प्राणमये बुद्धिं स्थापयन्ति, अहं कीदृश अस्मि? अहं प्राणः अस्मि, स च प्राणः सर्वेषामपि भूतानाम् आत्मा, अतः अहमपि सर्वेषां भूतानाम् आत्मा। कुतः आत्मा इत्युच्यते? यतः आत्मा नाम स्वरूपं। कुतः इति चेत् जीवनहेतुत्वात्। प्राणः अस्ति चेदेव सर्वे जीवन्ति। अतः अहं तु इदानीं प्राणरूपः, अतः अहं सर्वेषामपि भूतानाम् आत्मा इति ये उपासनं कुर्वन्ति ते सर्वमेव आयुरस्मिन् लोके यन्ति। तत्र वाक्यं कथमस्ति? सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते इत्यस्ति। तस्मात् सर्वायुषमुच्यते इत्यनन्तरं सर्वमेव त आयुर्यन्ति, सर्वम् एव ते आयुः यन्ति। तत्र सर्वमेव आयुः अस्मिन् लोके, समग्रम् आयुः इत्यर्थः। सर्वमेव आयुः नाम समग्रम् आयुः। यन्ति, यन्ति नाम प्राप्नुवन्ति। कुत्र? अस्मिन् लोके। तस्य अयमाशयः न अपमृत्युना म्रियन्ते, मध्ये अपमृत्यादिना न म्रियन्ते, सम्पूर्णम् आयुः तेषां कृते विधिना यत् प्राप्तं वर्तते आयुः, यदि 100 वर्षं चेत् 100 वर्षं सम्पूर्णं जीवन्ति, मध्ये अपमृत्या इत्यादिना न म्रियन्ते। प्राक् प्राप्तायुषः, प्राक् प्राप्तात् आयुषः। प्राक् प्राप्तात् इत्यस्य कः आशयः? प्रारब्ध कर्मवशात् सर्वेषामपि जीवानां जन्मसमये एव अस्य जीवस्य एतावद् आयुः इति निर्दिष्टं भवति। तावत् पर्यन्तम् इत्यर्थः। प्राक् प्राप्ताद् आयुषः अस्मिन् लोके न अपमृत्युना म्रियन्ते, पूर्वं ततः प्राग् न म्रियन्ते,
सम्पूर्णम् आयुः जीवित्वा सम्पूर्णं जीवनं कृत्वैव म्रियन्ते इदमेव प्राणोपासनस्य फलमस्ति प्राणमयोपासनस्य फलं वर्तते द्वितीयं व्याख्यानमुच्यते शतं वर्षाणि इति तु युक्तं सर्वमायुरिति श्रुतिप्रसिद्धे इदानीं सर्वमायुः इत्युक्तं तत्र सर्वमेव ते आयुर्यन्ति तर्हि सर्वशब्देन किं स्वीकर्तव्यम् इत्युक्ते अनन्तकालपर्यन्तं तिष्ठन्ति इति वा इति चेत् तत्र परिहारं वदन्ति शतं वर्षाणि इति तु युक्तं सर्वमायुरिति श्रुतिप्रसिद्धे तत्र मनुष्याणां सामान्यतया कति वर्षाणि जीवनं भवति इति चेत् सामान्यतया अनुभवेन पश्यामश्चेदपि अधिकाधिकं शतवर्षाणि अतः पूर्वं इदानीम् इतोपि न्यूनं स्यात् किन्तु सामान्यतया शतवर्षं मनुष्यस्य आयुः इति निर्णीतमस्ति न केवलम् अनुभवेन अपि तु श्रुत्यापि इदं निर्णीतमस्ति श्रुत्यापि प्रसिद्धमस्ति कथं श्रुतिप्रसिद्धेः का श्रुतिः शतायुः पुरुषः तत्र आशीर्वचने प्रायः इदमुच्यते तत्र शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुश्चेवेन्द्रिये प्रतितिष्ठति इति मन्त्रः तत्र शतमानं भवति शतायुः पुरुषः शत आयुः पुरुषः इति श्रुतिरेव वर्तते अतः पुरुषस्य मनुष्यस्य आयुः कियद्भवति शतायुर्भवति शतवर्षाणि भवन्ति इति प्रसिद्धमस्ति अतः अत्र सर्वशब्देन शतं वर्षाणि सम्पूर्णतया सह तिष्ठति इति वक्तुं शक्यते किं कारणं प्राणः हि भूतानाम् आयुः तस्मात् सर्वायुषमुच्यते इति तर्हि किं कारणं नाम कुतः तत्र तस्य सर्वायुष्टम् उच्यते इति चेत् तत्र उच्यते प्राणो हि भूतानाम् आयुः पुनः तत्र पुनरुक्तिः नाम पुनरुक्तिः इति न पुनः तत् स्मार्यते किं कारणम् इति पृष्टम् अनन्तरं प्राणो हि भूतानाम् आयुः इति समर्थकं वचनं प्राणो हि भूतानाम् आयुः तस्मात् सर्वायुषम् उच्यते इति प्राण एव सर्वेषामपि जीवानाम् आयुर्वर्तते अतः तदेव सर्वायुषम् इति शब्देन कथ्यते सर्वायुषं नाम अत्र शतं वर्षाणि इत्यर्थः तथा च इदानीं किमुक्तं यः यद् ध्यायति तदेव प्राप्नोति इति जातं कुतः प्राणं ध्यायति इदानीं सा प्राणोपासनं कुरुते तर्हि प्राणमेव प्राप्नोति तत्र उच्यते यो यद्गुणकं ब्रह्म उपास्ते स तद्गुणभाग् भवति इति अयं नियमः यः यस्य ध्यानं करोति सः तद्गुणभाग् भवति तस्य ये गुणाः ते गुणाः एतेन प्राप्यन्ते इत्यर्थः तथा च यो यद्गुणकं ब्रह्म उपास्ते यादृशं गुणविशिष्टत्वेन ब्रह्मणः उपासनं करोति सः तद्गुणभाग् भवति सः एव तद्गुणं प्राप्नोति कुतः यत् अन्ततो गत्वा ब्रह्मणः सर्वात्मकत्वं नित्यसच्चिदानन्दरूपत्वं ध्यातव्यमस्ति तदेव पुनः तस्य धर्मः भवति आत्मनः ब्रह्मविद् ब्रह्मैव भवति अन्ततो गत्वा अखण्डाकार वृत्त्या अहं ब्रह्मास्मि इति यदा वृत्तिर्भवति ततः परं तस्य यदा तत्र मुक्तिर्भवति तदानीं ब्रह्मैव भवति सः ब्रह्मरूपेण अवस्थितिः तस्य अतः यो यद्गुणकं ब्रह्म उपास्ते स तद्गुणभाग् भवति इति वर्तते अतः प्राणं यः अहम् इति चिन्तयति तादृश सर्वेषाम् आयुरूपस्य प्राणस्य चिन्तनस्य इदं फलं यत् सः अपि सर्वायुष्टं प्राप्नोति अर्थात् शतं वर्षाणि मनुष्यस्य प्रसिद्धं वर्तते तत् प्राप्नोति विद्याफलप्राप्तेः हेत्वर्थं पुनर्वचनं प्राणो इति अर्थात् तत्र पुनः किमर्थम् उक्तम् इति चेत् विद्याफलप्राप्तेः हेत्वर्थं विद्याफलप्राप्तेः कारणत्वं वक्तुम् इति पुनर्वचनं प्राणो हि भूतानाम् आयुः तस्मात् सर्वायुषमुच्यत इति तत्र पुनः श्रावितमस्ति तस्य पूर्वस्य अन्नमयस्य एष एव तत्र अग्रे किमस्ति तस्यैष एव शारीर आत्मा यः पूर्वस्य इति वाक्यमस्ति तस्य विवरणं क्रियते तस्य पूर्वस्य अन्नमयस्य एषः एव शरीरे अन्नमये भवः शारीरः आत्मा तस्य पूर्वस्य इदानीं किमुच्यते इदं तु मनसि स्थापनीयं तत्र आनन्दमय अधिकरणं वर्तते शारीरकमीमांसायाम् अर्थात् ब्रह्मसूत्रे तत्र भाष्यकारैः
एतादृश तैत्तिरीयोपनिषदः ब्रह्मानन्दवल्लीमाश्रित्यैव वस्तुतः तदधिकरणमस्ति। तत्र भाष्यकारैः मतद्वयम् उपस्थापितम्। एकं तु वृत्तिकारमतम् एकम् उपस्थापितम् आदौ। वृत्तिकाराणां मतमाश्रित्य आनन्दमयस्य आत्मत्वं स्थापितम्। अर्थात् वृत्तिकाराः नाम शङ्कराचार्याणाम् अपेक्षया पूर्वतनव्याख्याकाराः सन्ति। तेषां ग्रन्थाः नोपलभ्यन्ते, किन्तु शङ्कराचार्यैः तत्र तत्र उल्लेखः यः कृतः तेन ज्ञायते यत् वृत्तिकाराणां मतमिदमासीदिति। तत्र आदौ वृत्तिकाराणां मतम् उपस्थापयन्ति आचार्याः, तदानुगुण्येन सूत्राणामपि अन्वयं कुर्वन्ति। तत्र किमुक्तम्? आनन्दमयाधिकरणे आनन्दमय एव आत्मा इति उपस्थापितम्। अन्यत्र सर्वत्रापि विकारार्थे मयट्, आनन्दमय इत्यत्र प्राचुर्यार्थे मयट् इति वृत्तिकाराणां मतं स्वीकृत्य आदौ आनन्दमयः आत्मा अर्थात् पञ्चमः यः कोशः सः आत्मत्वेन अत्र गृहीतः। ततः परं भाष्यकारैः स्वमतम् उपस्थाप्यते। वस्तुतः आनन्दमयः आत्मा भवितुं नार्हति। कुतः? यतः आनन्दमय इत्यत्रापि मयट् प्रत्ययः श्रूयते। किञ्च ब्रह्मपुच्छं प्रतिष्ठा इत्यत्र स्वपदेनैव ब्रह्मणः ग्रहणं कृतमस्ति। अर्थात् ब्रह्मवाचकशब्देनैव ब्रह्मणः साक्षात् ग्रहणं कृतं वर्तते। अतः पुच्छशब्देन निर्दिष्टम् एव ब्रह्म वस्तुतः ब्रह्म न तु आनन्दमयः इति। अनन्तरं वृत्तिकाराणां मतस्य निषेधनं कृत्वा खण्डयित्वा तदनुगुण्येन अर्थात् ब्रह्मपुच्छं प्रतिष्ठा इत्यत्र श्रूयमाण पुच्छशब्देन निर्दिष्टं ब्रह्मैव आत्मा इति यन्मतं वस्तुतः तन्मतम् आधारीकृत्य पुनः तदाधारेण पुनः सूत्राणां व्याख्यानम् आचार्याः कुर्वन्ति इति अयं विशेषः ज्ञातव्यः। अत्र इदानीं वृत्तिकाराणां मतमाश्रित्य इदम् अग्रिमवाक्यमुच्यते। किमिति? तस्य पूर्वस्य अन्नमयस्य एषः एव शरीरे अन्नमये भवः शारीरः आत्मा य एष प्राणमयः। तस्य पूर्वस्य अन्नमयस्य एष एव शरीरे अन्नमये भवः शारीरः अर्थात् अन्नमयस्य शरीरे भवः अन्नमयस्य अन्तः यः वर्तते प्राणमयः स एव तस्य आत्मा वर्तते। य एष प्राणमयः एषः यः प्राणमयः सः एव शारीरः आत्मा इत्यर्थः। शारीर आत्मा शरीरे भवः शारीरः तादृशः आत्मा अस्ति इति। तथा च वस्तुतस्तु अत्र तादृशस्य प्राणमयस्यापि आत्मत्वं न सम्भवति इति तु वयम् अग्रे ज्ञास्यामः। तत्र अधिकरणे तु विशिष्टतया प्रतिपादितमस्ति। अत्रापि अन्ते आनन्दमयपर्यायः यदा आयाति तदानीम् अत्रापि किञ्चित् विशदतया आनन्दमयस्य आत्मत्वं नास्ति, अपि तु ब्रह्मपुच्छं प्रतिष्ठा इत्यत्र श्रूयमाण पुच्छशब्देन निर्दिष्टस्य ब्रह्मणः एव अत्र आत्मत्वमिति अनन्तरं तत्र विशिष्टतया प्रतिपादयन्ति। इदानीं तस्माद्वा एतस्मात् इत्युक्तार्थमन्यत् इति। तत्र अग्रे तस्माद्वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः इति। एतावत्पर्यन्तम् इदानीम् आचार्याः भाष्यकाराः व्याख्यानं न कुर्वन्ति। कुतः? यतः पूर्वतन पर्यायेपि एवमेव मन्त्राः आसन्, अग्रेपि आगमिष्यन्ति। तत्र सर्वत्रापि अन्नमयस्य पर्याये यः अर्थः उक्तः स एव अर्थः अन्यत्रापि ग्राह्यः इति पूर्वमेव उक्तमासीत्। तथा च तस्माद्वा एतस्मात् प्राणमयात् अन्यः अन्तरः आत्मा मनोमयः, अन्तः विद्यमानः मनोमयः यः वर्तते स एव आत्मा। तेन एषः पूर्णः। कः? एषः प्राणमयः तेन पूर्णो वर्तते। स वा एष पुरुषविध एव। एवमेव पुरुषाकृतित्वमपि उच्यते। यथा मूषानिषिक्तद्रुतताम्रवत् इत्यादिकम् अस्माभिर्दृष्टं। पुरुषविध एव नाम पुरुषाकार एव। तस्य पुरुषविधताम् अनु अयं पुरुषविधः। अर्थात् प्राणमयस्य पुरुषाकारत्वम् अन्नमयेन प्राप्तमस्ति, तर्हि प्राणमयेऽपि इदानीं पुरुषाकारत्वं वर्तते। तादृशपुरुषाकारत्वम् इदानीं मनोमयेऽपि आयाति। कुतः? यतः मनोमयं प्रति प्राणमयः मूषास्थानीयः अस्ति। अतः प्राणमयेन
यः पुरुषाकारः प्राप्तः सः पुरुषाकारः मनोमयेऽपि अनुगच्छति इति एतावत्पर्यन्तं जातम्। इतः परं किं भवेत् इति चेत् तत्र तस्य यजुरेव शिरः इति वस्तुतः व्याख्यानम् आरम्भणीयमस्ति। तत्र आचार्याः वदन्ति तस्माद्वा एतस्माद् इत्युक्तम् इति उक्तार्थमन्यत्। उक्तार्थं नाम पूर्वमेव अस्य मन्त्रस्य अर्थः कः इति उक्तमस्ति। अन्योन्तरम् आत्मा मनोमयः, अन्यः अन्तरम् आत्मा मनोमयः। अन्यः नाम प्राणमयस्यापि अन्तः विद्यमानः, अन्तरम् अन्तः विद्यमानः आत्मा मनोमयः। मन इति संकल्पाद्यात्मकम् अन्तःकरणं तन्मयः मनोमयः यथा अन्नमयः। मन इति संकल्पाद्यात्मकम् अन्तःकरणम्, अर्थात् मनः बुद्धिः इति द्वयमस्ति, तद् अन्तःकरणम् इत्युच्यते। तथा च अन्तःकरणम् इत्युक्ते तत्र चित्तम् अहङ्कारः इत्यपि केचन वदन्ति अन्तःकरणचतुष्टयमिति। अन्तःकरणद्वयम् एव इदानीं यथा सूक्ष्मशरीरस्य गणना क्रियते तदानीं 17 अवयवाः इत्युच्यन्ते, तदानीं तु अन्तःकरणं द्वयमिति स्वीकृत्य व्यवहारः कृतः। प्रायः अन्तःकरणं द्वयम् इति तत्र वेदान्तिनां व्यवहारः अस्ति। तत्र बुद्धिः मनः एतद्द्वयमपि एकस्यैव अन्तःकरणस्य वृत्तिभेदः इत्युच्यते। अतः अत्र वृत्तिभेदो नाम कोऽर्थः? वृत्तिर्नाम कार्यमित्यर्थः। तत्र कार्यभेदो वर्तते। मनसः किञ्चित् कार्यं वर्तते, अनन्तरं बुद्धेरपि कार्यं किञ्चित् भिन्नम् अस्ति। तथा च मनसः कार्यं किमिति चेत् सङ्कल्पविकल्पाद्यात्मकं मनः इत्युच्यते। सङ्कल्पविकल्पाद्यात्मकं मनः, निश्चयात्मिका बुद्धिः। तथा च मनः किं करोति? सङ्कल्पं करोति, विकल्पं करोति, संशयं करोति। एतदेव यस्य कार्यं वर्तते तदन्तःकरणं मनः इत्युच्यते। तदेव अत्र उक्तं मनसः असाधारणकार्यमुच्यते। मन इति सङ्कल्पाद्यात्मकम् अन्तःकरणं तन्मयः मनोमयः यथा अन्नमयः। तन्मयः नाम तद्विकारः, यथा अन्नमयः, यथा अन्नविकारः अन्नमयः इत्युच्यते तद्वत् मनोमयः। सोऽयं प्राणमयस्य आभ्यन्तरः आत्मा। एषः प्राणमयः सङ्कल्पाद्यात्मकः, सः प्राणमयस्य आभ्यन्तरः, अन्तरं विद्यमानः, अन्तः विद्यमानः इत्यर्थः। आत्मा तस्य स्वरूपं, तस्य अवयवाः इदानीं वक्तव्याः। तस्य यजुरेव शिरः। इदानीं प्राणमयस्य मनोमयस्य अवयवाः उच्यन्ते। तस्य यजुरेव शिरः। यजुर्वेदः, यजुर्वेद एव शिरः। यजुरिति अनियताक्षरपादावसानः मन्त्रविशेषः तज्जातीयवचनः यजुःशब्दः। तस्य शिरस्त्वं प्राधान्यात्। तत्र शिर आदिकल्पना इदानीं यथा पूर्वं कृता वर्तते तद्वदेव इदानीम् अस्मिन् पर्यायेपि क्रियते। नाम मनोमयस्यापि शिर आदि कल्पना क्रियते। अस्य मनोमयस्य शिरः किम् इति पृष्टे सति उच्यते तस्य यजुरेव शिरः। यजुः नाम अत्र यजुर्वेदः इत्यर्थः। एवमेव अग्रे तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः। ऋग्वेदः दक्षिणः पक्षः, सामवेदः उत्तरः पक्षः इति एवं रूपेण अवयवकल्पना क्रियते। आदौ किमुक्तं? शिरः कल्प्यते। शिरः प्रधानं भवति शरीरे। तथा च शिरस्त्वं कस्य इति चेत् यजुर्वेदस्य। तदेव उक्तं तस्य यजुरेव शिरः। यजुरिति अनियताक्षरपादावसानः। इदानीं यजुः इत्युच्यते, ऋक् इत्युच्यते, साम इत्युच्यते। तर्हि यजुः नाम कोऽर्थः? अनियताक्षरपादावसानः। अत्र भेदः उच्यते अन्येभ्यः वेदेभ्यः यजुर्वेदस्य। पश्यन्तु, ऋग्वेदे तावत् छन्दांसि भवन्ति। मीटर् इत्युच्यते खलु छन्दः। तर्हि तत्र वृत्तं भवति, छन्दः भवति, पद्यरूपेण भवति, यतः स्तुत्यात्मिका अस्ति ऋक्। अनन्तरं यजुर्वेदे तावत् नियताक्षराणि न भवन्ति, नियतपादाः नियताक्षराणि च न भवन्ति। तत्र यथा ऋग्वेदे नियताक्षराणि भवन्ति, पादाः भवन्ति वाक्यस्य, न तथा अत्र नियत अक्षरपादावसानः।
न नियताक्षरपादावसानः इत्यर्थः। यथा दीर्घ गद्यरूपेण चलति यजुर्वेदः, अतः बहुदीर्घकालपर्यन्तम् एकैकं वाक्यं भवति। तस्यैवं विदुषो यज्ञस्यात्मा यजमानः श्रद्धा पत्नी शरीरमिध्वमुरो वेदुर्लोमानि बर्हिः। एवं रूपेण दीर्घं वाक्यं, तथा च मध्ये स्थगनमपि न भवति। एवं रूपेण नियताक्षरपादावसानत्वम् अस्य यस्य न वर्तते, गद्यरूपेण च यद्भवति। किञ्च वेदेषु यत् प्रधानं भवति, प्रधानं नाम तत्र हवने यदा यागः क्रियते तत्र अध्वर्युः इति कश्चन भवति। चत्वारः भवन्ति, होता, उद्गाता, अध्वर्युः, ब्रह्म इति। तत्र अध्वर्युः यः वर्तते सः यजुर्वेदीयः। अध्वर्युना एव सर्वं हूयते, अन्ये सर्वेपि सदस्याः भवन्ति। तथा च अध्वर्युः यथा मुख्यः भवति, तस्य वेदः यजुर्वेदः। सः यजुर्वेदमन्त्रैरेव यागं करोति। तथा च सर्वाणि कर्माणि प्रायः यजुर्वेदेन तत्र निरुक्तानि वर्तन्ते, यजुर्वेदे एव विवृतान्यपि सन्ति। अतः यजुः यागः, यागसम्बद्ध नाम कर्मसम्बद्धविषयाः प्राधान्येन यजुर्वेदे वर्तन्ते। अतः यजुर्वेदः प्रधानः। इतोपि उच्यते प्राधान्यञ्च यागादौ सन्निपत्य उपकारात्। तत्र पूर्वं किमुक्तं, यजुः शब्दः, एवं खलु वाक्यं पश्यन्तु। यजुरिति अनियताक्षरपादावसानः मन्त्रविशेषः, मन्त्रविशेषो वर्तते, तदेव यजुःशब्देन उच्यते। तज्जातीयवचनः यजुःशब्दः, अर्थात् वेदे ये मन्त्राः वर्तन्ते अनियतपादाक्षरावसानाः, ते अत्र यजुःशब्देन कथ्यन्ते। तस्य यजुः यजुर्वेदस्य यजुःशब्दः तस्य शिरस्त्वं प्राधान्यात्। यजुर्वेदस्य शिरस्त्वं, शिरस्त्वं नाम अर्थः यथा शिरसः अथवा तत्र वक्त्रस्य अथवा मुखस्य शिरसः अङ्गानां मध्ये प्राधान्यं भवति, तद्वत् वेदानां मध्ये यजुषः प्राधान्यं वर्तते इत्यर्थः। शिरस्त्वं प्राधान्यात्। कथं प्राधान्यं यजुर्वेदस्य, तदुच्यते प्राधान्यञ्च यागादौ सन्निपत्य उपकारात्। हेतुरुच्यते कुतः यजुर्वेदस्य प्राधान्यं, यागादौ स्वरूप उपकार्य अंगत्वात् इत्यर्थः। अर्थः सन्निपत्य उपकारात् इत्युक्ते सन्निपत्योपकारकम् आरादुपकारकम् इति उपकारकद्वयं भवति यागादिषु कर्मसु। तथा च सन्निपत्योपकारकम् अत्यन्तं सन्निकृष्टं भवति, आरादुपकारकं नाम दूरादुपकारकं भवति, दूरात् तस्य साधनत्वं भवति इत्यर्थः। सन्निपत्योपकारकत्वं यागादौ यजुर्मन्त्राणां वर्तते। कुतः इति चेत् तत्र स्वरूप उपकार्यत्वं वर्तते। स्वरूपप्राप्तौ उपकार्यत्वं यजुर्मन्त्राणाम् अस्ति। तदेव उच्यते किमिति, यजुषा हि हविर्दीयते। स्वरूपं नाम कोऽर्थः भवति, तत्र यागस्य द्वे रूपे, द्रव्यं देवता च इत्युच्यते। तर्हि देवतामुद्दिश्य द्रव्यत्याग एव यागः। तर्हि देवतामुद्दिश्य यदा द्रव्यत्यागः कर्तव्यः तदानीं मन्त्रोच्चारणं कर्तव्यं भवति। मन्त्रोच्चारणं विना यागादिकं न सम्पद्यते। तथा च यागस्य द्वे रूपे द्रव्यं देवता च। तत्र हविः दातव्या अस्ति। तादृशहविस्त्यागः यदि कर्तव्यः, हविषः त्यागः यदि कर्तव्यः, तदानीं यजुर्मन्त्राः प्रयुज्यन्ते। तथा च यजुषा हि हविर्दीयते। कथं दीयते, स्वाहाकारादिना, अग्नये स्वाहा, एवं रूपेण अन्यान्य देवताभ्यः स्वाहाकारान्ततया हविर्दीयते। तादृश हविः प्रदाने मन्त्राणाम् उपयोगः भवति, यजुर्मन्त्राणाम् उपयोगः भवति। अतः यजुर्वेदस्य प्राधान्यम् इति एकं व्याख्यानम्। तत्र वाचनिकी वा शिर आदिकल्पना सर्वत्र, अथवा शिरादिकल्पना तत्र प्राधान्यं स्वीकृत्यैव कृतं, गौणमुख्यभावः अस्ति इति अस्वीकृत्यापि अत्र व्यवस्थापनं कर्तुं शक्यम् इति भाष्यकाराः वदन्ति। वाचनिकी वा शिरादिकल्पना सर्वत्र, वाचनिकी नाम पारिभाषिकं वा इदम् इत्यर्थः। तत्र वस्तुतः प्राधान्यम् अस्ति न वा इत्यादि विचारम् अकृत्वापि इदं
किं भवितुमर्हति सङ्गमयितुं शक्यते अतः पारिभाषिकमिति वा स्वीक्रियतां चिन्ता नास्ति वाचनिकी वा श्नादिकल्पना सर्वत्र मनसो हि स्थानप्रयत्न नादस्वरवर्णपदवाक्यविषया तत्सङ्कल्पात्मिका तद्भाविता वृत्तिः श्रोत्रादिकरणद्वारा यजुस्सङ्केतविशिष्टा यजुरित्युच्यते इदानीं प्रश्नः अत्र कथं तत्र शब्दराशि विशेषस्य यजुर्वेदस्य कथं तत्र मनोमयस्य शिरस्त्वमुच्यते अतः मनोमयकोशस्य शिरस्त्वं वक्तव्यं चेत् तस्य मनोरूपत्वं वक्तव्यं यथा पूर्वं प्राणादीनां शिरादिकल्पना कृता तत्र प्राणमयस्य अङ्गानामेव किमुक्तं तत्र तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः इत्युक्ते तस्यैव अवयवानां शिरादित्वेन रूपेण तत्र कथितमस्ति किन्तु अत्र वेदानाम् उच्यते अस्य प्राणमयस्य अस्य मनोमयस्य अङ्गानि कानि इति चेत् वेदाः न वेदानां शिरादिकल्पना क्रियते शिरस्त्वं यजुर्वेदस्य एवमेव अग्रे दक्षिणः पक्षः उत्तरः पक्षः ऋग्दक्षिणः पक्षः सामोत्तरः पक्षः इति वेदानाम् अङ्गत्वम् अत्र कल्प्यते अवयवत्वं कल्प्यते इदं कथम् इति मध्ये शङ्का क्रियते तदानीं भाष्यकारैः उच्यते किमिति मनसो हि स्थानप्रयत्ननादस्वरवर्णपदवाक्यविषया इत्युक्ते मन्त्राः ये वर्तन्ते ते मन्त्राः बाह्यवस्तुरूपेण न सन्ति यद्यपि वयं शब्देन उच्चारणं कुर्मः शब्देन उच्चारणं कुर्मश्चेदपि वस्तुतः तेषां स्वरूपं किमिति चेत् मनोवृत्तिरूपमेव तथा च मनोवृत्त्यात्मकत्वं वेदानाम् अतः अत्र मनोमयत्वं तेषां भवति अतः वेदाः मनोमयरूपाः जाताः नाम मनोवृत्तिरूपाः जाताः तस्यैव विवरणं कुर्वन्ति कथं मनोमयत्वं वेदानामिति पश्यन्तु मनसो हि स्थानप्रयत्ननादस्वरवर्णपदवाक्यविषया तत्सङ्कल्पात्मिका तद्भाविता वृत्तिः श्रोत्रादिकरणद्वारा यजुस्सङ्केतविशिष्टा यजुरित्युच्यते तत्र यजुः नाम किम् इति चेत् इदं विवरणं कृतं भाष्यकारैः तथा च स्थान इति शब्देन स्थानानि सन्ति खलु वर्णोच्चारणस्थानानि ताल्वादिस्थानानि तालु कण्ठ इत्यादि स्थानानि तथा च ताल्वादिस्थानेषु यदा वायुअभिघातः भवति अथवा वायुअभिघात अनुकूलप्रयत्नः यदा जायते तदानीं तादृशप्रयत्नेन तत्र कश्चन ध्वनिः उत्पद्यते तदेव नाद इत्यादि ध्वनयः सन्ति नादादयः तर्हि तादृश नाद तदेव उच्यते स्थानप्रयत्ननाद इत्युक्तम् तत्र प्रयत्नः आभ्यन्तरप्रयत्नः बाह्यप्रयत्नः इति द्विधा अस्ति स्थानान्यपि सन्ति ताल्वादिस्थानानि अनन्तरं यदा तत्र वायुताडनं भवति तदानीं प्रयत्नेन तत्र नादादिस्वराः उत्पद्यन्ते तथा च ध्वनिः उत्पद्यते नादः इति ध्वनिः अनन्तरं स्वरः तादृशध्वनिना तत्र उदात्तादि स्वराः अभिव्यज्यन्ते अतः नाद स्वराः इदानीम् अभिव्यज्यन्ते ततः परं वर्णपदवाक्यविषया इत्यस्ति वर्णाः इत्युक्ते तादृश उदात्त अनुदात्त स्वरित इति स्वरविशिष्टाः एव वर्णाः इति कथ्यन्ते तादृशवर्णाः एवमेव ते एव पदानि भवन्ति वर्णाः एव क्रमेण यदा योजितानि भवन्ति तदानीम् अर्थवत्तया यदा योजितानि भवन्ति तदानीं पदानि इत्युच्यन्ते अनन्तरं पदानामपि पुनः समूहः अर्थवत्तया समूहः एव वाक्यम् इत्युच्यते इत्येवं रूपेण वाक्यानि अनन्तरं एतादृश वाक्यानि पदानि च वाक्यानि च विषयाः यस्यां वृत्तौ अर्थात् यस्यां मनोवृत्तौ एते सर्वेपि विषयाः वर्तन्ते सा मनोवृत्तिरेव यजुःशब्देन कथ्यते अर्थात् यदा वयम् उच्चारणं कुर्मः तत्र यजुर्मन्त्राणाम् उच्चारणं कुर्मः तदानीं तत्र वायुताडनं भवति ताल्वादिस्थानेषु
प्रयत्नेन यदा तत्र स्वरादि नाम नादादिध्वनिना स्वरादि अभिव्यक्तिः भवति तादृशस्वरादिविशिष्ट शब्द नाम वर्णानां वर्णसमूहानाम् अनन्तरं वर्णसमूहात्मकपदानां पदसमूहात्मकवाक्यानां तत्र उच्चारणं भवति तद्रूप मनोवृत्तिरपि उत्पद्यते अतः इदानीं यजुः किं रूपा इति चेत् मनोवृत्तिरूपा वर्तते इत्यर्थः तदेव यजुःशब्देन कथ्यते मनसो हि स्थानप्रयत्ननादस्वरवर्णपदवाक्यविषया तत्सङ्कल्पात्मिका इत्युक्ते इदानीं वाक्यानि उत्पन्नानि तेषु वर्णपदवाक्येषु पूर्वोक्त अनियताक्षरपादावसानत्व संकल्पनं भवति तत्र संकल्परूपा भवति इत्युक्ते सादृशमनोवृत्तिर्जायते इत्यर्थः तदेव संकल्पो नाम अत्र मनोवृत्तिरुच्यते तादृशसंकल्परूपा वृत्तिरुत्पद्यते तया भाविता वृत्तिः तदेव उच्यते तत्सङ्कल्पात्मिका तद्भाविता वृत्तिः इत्युक्ते वृत्तेः संकल्पात्मकत्वमस्ति इदानीं संकल्प एव तस्य स्वरूपमस्ति तादृशसङ्कल्पात्मिका वृत्तिः अनन्तरं तद्भाविता च वृत्तिः तद्भाविता नाम यजुर्वेदो अयम् इत्याकार विशिष्टतया तस्याः वृत्तेः इत्यर्थः नाम तादृशी काचित् वृत्तिरुत्पद्यते मन्त्राणाम् उच्चारणेन यस्यां वृत्तौ संकल्पः भवति नाम अयं यजुः इति संकल्पः एवमेव तद्भाविता च तद्भावितत्वं च भवति यजुर्वेदो अयम् इत्याकारक आकारः अपि भवति वृत्तेः कश्चन आकारः भवति इत्युच्यते सर्वत्रापि घटाकारिका वृत्तिः पटाकारिका वृत्तिः एवमेव अत्र यजुर्वेदोऽयम् इति आकारक वृत्तिः सा तादृश वृत्तिः श्रोत्रादिकरणद्वारा इत्युक्ते श्रोत्राख्यं करणं द्वारं यस्याः इत्यर्थः तथा च श्रोत्रादिकरणद्वारा श्रोत्रादीनि इन्द्रियाणि सन्ति तद्वारा यजुस्सङ्केतविशिष्टा यजुरित्युच्यते यजुस्सङ्केतविशिष्टा भवति सा इत्युक्ते तत्र प्रथमं शब्दराशिविशेषे गृहीतोऽपि सङ्केतः पश्चात् तद्विषयकवृत्तिविशेषविषयतया कल्प्यते अर्थात् पूर्वम् इदानीं यद्यपि वृत्तिरूपेण यजुर्वेदोऽयम् इति सङ्कल्पितमस्ति तद्भावनापि जाता अस्ति तस्यैव तादृशवृत्तेरेव यजुः इति सङ्केतः भवति यजुरिति संज्ञा भवति नाम भवति इत्यर्थः तथा च तदेव यजुरित्युच्यते तदानीम् इदानीं कस्य सङ्केतः जातः मनोवृत्तेः तथा च मनोवृत्तिः इदानीं यजुःशब्देन कथ्यते इत्यर्थः तथा च अत्र तस्य यजुरेव शिरः इत्यस्य कः आशयः एवं रूपेण मनोवृत्त्यात्मक मन्त्राः ये भवन्ति मन्त्राः नाम इदानीं वृत्त्यात्मकमन्त्राः जाताः तदेव अत्र यजुःशब्देन कथ्यते अतः मनोवृत्तिरूपाः एव वेदाः एवं ऋक् एवं च साम एवमेव दक्षिणः पक्षः उत्तरः पक्षः इति अग्रे कथ्यमान ऋग्वेदस्यापि सामवेदस्यापि इयमेव स्थितिः तत् नाम यथा यजुषः एवमेव ऋगादेरपि तुल्यन्यायेन मनोवृत्त्यात्मकत्वम् इत्यर्थः एवं च ऋक् एवं च साम एवं च मनोवृत्तित्वे मन्त्राणां वृत्तिरेव आवर्त्यते इति मानसो जपः उपपद्यते यदि एवं रूपेण यजुर्वेदादीनां मानसत्वं स्वीक्रियते चेत् नाम मनोवृत्तिरूपत्वं स्वीक्रियते चेत् तदानीमेव मन्त्राणां एतादृश मनोवृत्तिरूपमन्त्राणां वृत्तिरेव वृत्ति नाम आवृत्तिरेव आवर्तते पुनः तादृश मन्त्राणां या वृत्तिः अन्तःकरणवृत्तिः तादृशवृत्तीनाम् आवर्तनमेव मानसो जपः इति वक्तुं शक्यते तथा च मन्त्राणां मानसः जपः कर्तव्यः इति खलु उच्यते यदि मन्त्राः घटपटादि बाह्यपदार्थरूपाः यदि भवन्ति तर्हि तेषां मनोवृत्तौ कथम् आवर्तनं कर्तुं शक्यते स्म तथा च मन्त्राः नाम अत्र इदानीं मनोवृत्तिरूपाः इत्यत एव तेषां मानसः जपः उपपद्यते मानसः जपः वेदे बहुत्र उपदिष्टः अस्ति अतः मनोवृत्तित्वे मन्त्राणां वृत्तिरेव आवर्त्यते इति मानसो जपः उपपद्यते तादृशवृत्तिः इदानीं मनोवृत्तेस्तु आवर्तनं शक्यते कर्तुं
अतः मनोवृत्तीनाम् आवर्तनं भवति तादृशमनोवृत्त्यात्मकमन्त्राणां मनोवृत्तिरूपत्वादेव आवर्तनं सम्भवति इत्यतः मानसः जपः यः विहितः अस्ति वेदे सः सम्पद्यते तदुपपद्यते अन्यथा अन्यथा नाम यदि बाह्यविषयत्वं बाह्यवस्तुत्वं यदि मन्त्राणां स्वीक्रियते तदानीम् अविषयत्वात् नाम तत्र मनोवृत्तिरूपत्वं तेषां न भवति इत्यतः मन्त्रः न आवर्तयितुं शक्यः यथा घटः आवर्तयितुं न शक्यते पटः आवर्तयितुं न शक्यते बाह्यवस्तुत्वादेव अतः एते मन्त्राणामपि एवं स्थितिः तदानीं मन्त्राणामपि आवर्तनं कर्तुं न शक्यते स्म अतः न आवर्तयितुं शक्यः घटादिवदिति यथा घटादयः आवर्तयितुं घटम् आवर्तयतु इति न कोऽपि वदति मन्त्रम् आवर्तयतु इति वदति स्मरणम् आवर्तयतु इति वदति संस्कारम् आवर्तयतु कदाचित् वक्तुं शक्यते एवं रूपेण किन्तु बाह्यवस्तूनां तथा आवृत्तिः न सम्भवति किन्तु मन्त्राणाम् आवृत्तिस्तु विहितः अस्ति वेदे एतेन ज्ञायते मन्त्राणां मनोरूपत्वं मनोमयत्वम् अथवा मनोवृत्त्यात्मकत्वम् इति अतः मानसो जपः नोपपद्येत कदा नोपपद्येत यदि तस्य मनोवृत्तिरूपत्वं न स्वीक्रियते इत्यर्थः तथा च अत्र एतेन अद्यतनकक्षां समापयामः अग्रिमपाठं श्वः पश्यामः ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्तिः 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 सन्देहाः सन्ति चेत् प्रष्टुं शक्नुवन्ति स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः रामकृष्णाय ते नमः।